प्रिय मित्रों नमस्कार। परमार्थ एस्ट्रो में आपका बहुत बहुत स्वागत। आज हम पुनः मंत्र संहिता अध्ययन क्रम में मंत्र संख्या 201 से 300 तक के मंत्रों का अध्ययन करेंगे। आइए आरंभ करते हैं। निररिति मंत्रः हरिः ॐ मा अशुन्वन्तमयजमानमिच्छस्ते नश्येत्यामन्विहितस्करस्य अन्यमस्मदिच्छसात इति या नमो देवनिरृते तुभ्यमस्तु। वरुणमन्त्रः इमं मे वरुणश्रुधीहवमद्याच मृडय त्वामवस्युराचके। वायुमन्त्रः आनो नियुद्भिः सतिनीभिरध्वरगुं सहस्रिणीभिरुवायाहि जज्ञं मा वायो अस्मिन् सवने मादय स्वजूयं पात स्वस्तिभिः सदा नः। कुबेरमन्त्रः वयगुं सोमव्रते तव मनस्तनु कुबिभ्रतः प्रजावन्तः सचेमहि। शिवमन्त्रः तमीशानं जगतस्तस्थु गजपतिं धियं जिन्वमवसे हूमहे वयं मा पूखानो जता वेदसामसद्विधे रक्षिता पायुरदग्धः स्वस्तये। ब्रह्ममन्त्रः ब्रह्मजज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुचो वेन आवह। सबुद्नया उपमा अस्य विष्ठाः सतश्च जोनिम सतश्च विवः। अनन्तमन्त्रः स्यो न पृथिविनो भवानृक्षरा निवेशनि दक्षानः शर्म सप्रथाः। अथ क्षेत्रपालमन्त्रः न हि स्पसमविदनन्यमस्माद्वै स्वानरात् पुर एतारमग्नेः एमे नमवृधन्नमृता अमर्त्यं वै स्वानरं चैत्रजितियाय देवाः। अथ अग्नेर्ध्यानमन्त्रः चत्वारि शृङ्गा त्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा वद्धो वृषभो रोरवीति महो देवो मर्त्या आविवेश। अथाष्टाहुतिमन्त्राः त्वन्नो अग्ने वरुणस्य विद्वान् देवस्य हेरो अवयासिष्ठाः यजिष्ठो वह्नितमः सोऽशुचानो विश्वाद्वेखागिंसि प्रमुह्यस्मत। स त्वन्नो अग्ने वमो भवोति नेधिष्ठो अस्या उखसो व्युष्टौ अवयक्ष्वनो वरुणगुंराराणो वीहि विर्लीकगुं सुहवो न एधि। इमं मे वरुणश्रुधीहवमद्या च मृडय त्वामवस्युराचके। तत्वाजामि ब्रह्मणा वन्दमानस्तदा शास्ते जजमानो हविर्भिः अहेडमानो वरुणे हवोद्युरुषगुं समान आयुः प्रमोखीः। अयाश्चाग्नेश्यनभिषस्तिपाश्च सत्यमित्वा मया असि। अयानो जज्ञं वहास्यानो धेहि भेखजगुं स्वाहा। जेते शतं वरुण जे सहस्रं जज्ञाः पाशा वितता महान्तः।
देभिर्नो अद्य सवितो तविष्णुर्विश्वे मुञ्चन्तु मरुतः स्वर्गाः उदुत्तमं वरुणपाशमस्मदवाधमं विमध्यमघुं श्रथाय अथा वयमादित्यव्रते तवा नागसो अदितये स्याम भवतन्नः समनसौ सचेतसा वरे पशौ मा जज्ञगुं हि गुं शिष्टं मा जज्ञपतिं जातवेदसौ शिवौ भवतमध्यनः अथ पूर्णाहुतिमन्त्राः समुद्रा दुर्मिर्मधुमा उदारधुपागुंसुना सममृतत्वमानट घृतस्य नाम गुह्यं जदस्ति जिह्वा देवानामृतस्य नाभिः वयन्नाम प्रब्रवामा घृतस्यांस्मिन् जज्ञे धारयामानमोभिः उपब्रह्मा शृणवच्छस्यामानं चतुः शृङ्गो वमिद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरो रवीति महो देवो मर्त्या आविवेश त्रिधा हितं पणिभिर्गुह्यमानं विदेवासो घृतमन्वविन्दन्न इन्द्र एकगुं सूर्य एकञ्जजानवेन देकगुं स्वधया निष्ठतक्षुः एता अर्हन्ति हृद्यात् समुद्राच्चतव्रजारिपुणानावचक्षे घृतस्य धारा अभिचाकसीमि हिरण्ययो वेतसो मध्य आसाम सम्यक् श्रवन्ति सरितो नधेना अन्तर्हृदा मनसा पूयमानाः एते अर्हन्त्युर्मयो घृतस्य मृगा इव क्षिपणोरीखमाणाः सिन्धोरिव प्राध्वने सुघनासो वातप्रमियः पतयन्ति जह्वाः घृतस्य धारा अरुको न वाजी काष्ठाभिन्दन्नूर्मिभिः पिन्वमानः अभिप्रवन्त समने वजोखाः कल्याण्यः स्मयमानासो अग्निम् घृतस्य धाराः समिधो न सन्तता जुखाणो हर्जति जातवेदाः कन्या इव वहतु मे तवा उ अन्यञ्जाना अभिचाकसीमि यत्र सोमः सूयते यत्र जज्ञो घृतस्य धारा अभितत्पवन्ते अभ्यर्थत सुष्टुतिं गव्यमाजिमस्मा सुभद्रा द्रविणानि दत्त इमं जज्ञं नयत देवता नो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वं भुवनमधिश्रितमन्तः समुद्रे धृद्यन्तरायुखि अपामनीके समिथे ज आभृतस्तमस्याम मधुमन्तन्त ऊर्मिम् पुनस्त्वादित्या रुद्रावसवः समिन्धता पुनर्ब्रह्माणो वसुनीथ जज्ञैः घृतेन त्वं तन्वं वर्धयस्व सत्याः सन्तु जजमानस्य कामाः पूर्णादविर्परापत सुपूर्णा पुनरापत
वसने विक्रीड़ा वह इखमूर्जघुं सतक्रतो स्वाहा अथ वसोर्धारा मंत्राः सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धामप्रियाणि सप्त होत्राः सप्त धात्वा जजन्ति सप्त जोनीरा प्रिणस्व घृतेन स्वाहा शुक्रज्योतिश्च चित्रज्योतिश्च सत्यज्योतिश्च ज्योतिमाश्च शुक्रश्च ऋतपाश्चात्यगुंहाः ईदृं चान्यादृं च सदृं च प्रतिसदृं च मितश्च सम्मितश्च सभराः ऋतश्च सत्यश्च ध्रुवश्च धरुणश्च धर्ता च विधर्ता च विधारयः ऋतजिच्च सत्यजिच्च सेनजिच्च सुखेणश्च अन्तिमित्रश्च दूरे अमित्रश्च गणः ईदृक्षास एतादृक्षास ऊखुणः सदृक्षासः प्रतिसदृक्षास एतन मितसश्च सम्मितासोनो अद्य सभरसो मरुतो जज्ञे अस्मिन्न स्वतमाश्च प्रघासी च सान्तपनश्च गृहमेधी च क्रीडी च साकी चो जेखी इन्द्रं दैवीर्विशो मरुतो नुवर्तमानो भवन्यथेन्द्रं दैवीर्विशो मरुतो नुवर्तमानो भवन्न एवमिमञ्जमानं दैवीश्च विशो मानुखीश्चानुवर्तमानो भवन्तु इमगुंस्तन मूर्जस्वन्तं धया पाम्रपि नमग्ने शरीरस्य मध्ये उत्संजुखस्व मधुमन्तमर्वं समुद्रियगुं सदनमाविशस्व घृतं मिमिक्षे घृतमस्य जो निर्घृते श्रितो घृतमवस्य धाम अनुख्वधमावह मादयस्व स्वाहा कृतं ऋखभवक्षि हव्यं मा अथ भस्मधारणमन्त्रः त्रायुखं जमदग्निः कश्यपस्य त्रायुखं मा जद्देवे कुत्रायुखं तन्नो अस्तु त्रायुखं मा अथ बहिर्होममन्त्रः देवा गातु विदो गातुं वित्वा गातुमित मनसस्पत इमं देव यज्ञगुं स्वाहा वाते धाः अथाभिषेकमन्त्राः आपो हिषामयो भुवस्तान ऊर्जे ददातन महिरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उसतीरिव मातरः तस्मा अरङ्गमामवोजस्य छयाय जिन्वथ आपो जनयथा च नः पुनन्तु मा पितरः सौम्यासः पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण सतायुखा पुनन्तु मा पितामहाः पुनन्तु प्रपितामहाः पवित्रेण सतायुखा विश्वमायुर्व्यस्वनै अग्न आयुगुं क्षिपवस आसुवोर्जमिखञ्चनः आरे बाधास्वदुच्छु नाम पुनन्तु मा देवजनाः पुनन्तु मनसा धियः पुनन्तु विश्वा भूतानि जातवेदः पुनीहि मा पवित्रेण पुनीहि मा शुक्रेण देवदीद्यत
अग्ने कृत्वा क्रतुरनु जते पवित्रमर्चिख्यग्ने विततमन्तरा ब्रह्मते न पुनातु मा पवमानः सो अद्यनः पवित्रेण विचर्खणिः जहपोता स पुनातु मा उभाभ्यां देव सवितः पवित्रेण सवेन च मां भुनीः विश्वतः वैश्वदेवी पुनती देव्या गाधस्यामि मा बहवयस्तन्नो वीतपृष्ठाः तया मदन्तः सदमादेकुवयगुंस्यामपतयोरयीणां मा चित्पतिर्मा पुनातु वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्य ते पवित्रपते पवित्रपूतस्य जतकामः पुने तक्षकेयं मा जाओखधीः सोमराज्ञिर्बहवीः सतविचक्षणाः तासामसिव त्वमुत्तमारङ्कामायसगुंहृदे जाओखधीः सोमराज्ञिर्विष्ठिताः पृथिवीमनु बृहस्पति प्रसूता अस्यै सन्दत्तवीर्यं मा पयः पृथिव्यां पय ओखधीकुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु महजं मा देवस्य त्वा सवितुः प्रसवेऽस्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मा सरस्वत्यै वाचो जन्तुर्जन्त्रिये दधामि बृहस्पतेष्ट्वा साम्राज्येनाभिषिञ्चाम्यसौ देवरयत्वा सरस्वत्यै वाचो जन्तुर्जन्त्रेणाग्नेः साम्राज्येनाभिषिञ्चामि देवस्य त्वा सवितुः प्रसवेऽश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्यां मा अश्विनोर्भैखर्येण तेजसे ब्रह्मवर्चसायाभिखिञ्चामि सरस्वत्यै वैखर्येण वीर्जाया नाद्यायाभिखिञ्चामीन्द्रसेन्द्रियेण बलाय श्रियै जर्षसे विखिञ्चामि विश्वानि देव सवितर्दुरितानि परासुव जद्भद्रं तन्न आसुव धामच्छदग्निरिन्द्रो ब्रह्मा देवो बृहस्पतिः सचेतसो विश्वे देवा यज्ञं प्रावन्तु नः शुभे त्वं जविष्ठदा सुखो निगाहि शृणुधि गिरः रक्षतो कमुत त्वना अन्नपते नस्य नो देहनमीवस्य सुक्मिणः प्रपदातारन्तारिख ऊर्जन्नो देहि द्विपदे चतुःपदे द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि अथ देवतामन्त्राः तत्रादौ शिवमन्त्रः ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च
विष्णुमन्त्रः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं मां समूढमस्य पांशुरे स्वाहा देवी मन्त्रः अम्बे अम्बिकेऽम्बालिके नमा नयति कश्चन सशस्तस्वकः सुभद्रिकां काम्पीलवासिनीं मा गणेशमन्त्रः गणानां त्वा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधं मा सूर्यमन्त्रः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्ययेन सविता रथेन देवो जाति भुवनानि पश्यन्न त्र्यम्बकमन्त्रः त्र्यम्बकं जजामहे सुगन्धिं पुष्टिवर्धनं मा गुरुवारुकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् ब्रह्ममन्त्रः ब्रह्मज्ञानं प्रथमं पुरस्ताद्विसीमतः सुरुचो वेन आवह शबुध्न्या उपमा अस्य विष्ठाः सतश्च योनिम सतश्च विवः स्कन्दमन्त्रः जदक्रन्दः प्रथमं जायमान उद्यं समुद्रा द्रुतवा पुरी खात सेनस्य पक्षा हरिणस्य बाहु उपसुत्य महिमं जातन्ते अर्वन्न सर्वमन्त्रः नमोस्तु सर्पेभ्यो जे के च पृथिवीमनु जे अन्तरिक्षे जे दिवितेभ्यः सर्वेभ्यो नमः हनुमन्मन्त्रः अस्मे रुद्रा मे हना पर्वतासो वृत्रहत्ये भरहूतौ स जोखाः जह सगुंसतेस्तुवते धायि वज्र इन्द्र ज्येष्ठा अस्मा अवन्तु देवाः सप्तर्षि मन्त्रः सप्तर्षयः प्रतिहिताः शरीरे सप्त रक्षन्ति सदमप्रमादम् सप्तापः स्वपतो लोकमीयुस्तत्र जागृतो अस्वप्नजौ सत्र सदौ च देवौ ध्रुवमन्त्रः ध्रुवक्षितिर्ध्रुवयो निर्ध्रुवासि ध्वं योनिमासि दशाधुय मुख्यस्य केतुं प्रथमं जुहाण श्विनार्ध्वजु साधयतामिह त्वा भूतमन्त्रः भूताय त्वा नारातेयस्वरभिविखे खन्ध्रिगुं हन्तादूजाः पृथिव्यामुर्वन्तरिक्षमन्वेमि पृथिव्यास्त्वानाभौ साधयाम्यदित्या उपस्तेऽग्ने हव्यगुं रक्ष विश्वकर्म मन्त्रः विश्वकर्मन्हविखा वर्धनेन त्रातारमिन्द्रमकृणोरवध्यम् तस्मै विशः समनमन्तपूर्वीरयमुग्रो विहव्यो जथा सत अगस्तिमन्त्रः कुम्भो वनिष्ठुर्जनिता सचिभिर्जस्मिन्यग्रे जोन्यां गर्भो अन्तः प्लासिर्व्यक्तः सतधार उत्सो दुहे न कुम्भी स्वधां पितृभ्यः कालिका मन्त्रः कन्या इव वहतु मे तवा उ अन्यञ्जाना अभिचाकसीमि जत्र सोमः सूयते जत्र जज्ञो घृतस्य धारा अभितत्पवन्ते लक्ष्मीमन्त्रः श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमस्विनौ व्यात्तं मा इष्णन्निखाणा मुम्मयिखाण सर्वलोकं मयिखाण स
सरस्वती मंत्र पंच नद्य सरस्वती मपियन्ति सस्रोतसः सरस्वती तु पंचधासो देशे भवत्सरित पृथ्वी मंत्र स्योना पृथिवीनो भवानक्षरा निवेशनी जच्छानः शर्म सप्रथाः अपां मंत्रः अप्स्वग्ने सधिष्ठव सौखधीरनुरुध्यसे गर्भे संजायसे पुनः तेजो मंत्रः अग्निन्दूतं पुरो दधे हव्यवाहमुपब्रुवे देवा आसाधयादिह वातो वा मनो वा गंधर्वाः सप्तविगुंसतिः ते अग्रे स्वमयुञ्जस्ते अस्मिन् जवमादधुः आकाशमन्त्रः जावाङ्कसा मधुमत्यश्विना सूनृतावती तया यज्ञं मिमिक्षतां मा देवतापत्नीमन्त्रः तं पत्नीभिरनुगच्छेम देवाः पुत्रैर्भ्रातृभिरुत वा हिरण्यैः नाकं गृभ्णानाः सुकृतस्य लोके तृतीये पृष्ठे अधिरोचने दिवः ऋग्वेदमन्त्रः अग्निबीले पुरोहितं यज्ञस्य देवमृत्युजं मा होतारं रत्नधातमं मा यजुर्वेदमन्त्रः इखे तोर्जे त्वा वायवस्थदेवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मण आप्यायध्वमज्ञा इन्द्राय भागं प्रजावतीरनमीवा आयक्ष्मामावस्तेन ईशतमागसगुं सो ध्रुवा अस्मिन् गोपतौ स्यात् बहवीर्यजमानस्य पशून् पाहि सामवेदमन्त्रः अग्न आयाहि वीतये घृणानो हव्यदातये निहोता सात् शिबरहिखि अथर्वणमन्त्रः सन्नो देवीरविष्टय आपो भवन्तु पीतये संजोरविस्रवन्तु नः वास्तुस्पतिमन्त्रः वास्तुस्पदे प्रतिजानीहस्मानस्वावेशो अनमीवो भवानः जत्वे महे प्रतितन्नो जुहस्व सन्नो भवद्विपदे सञ्चतुःपदे समुद्रमन्त्रः समुद्रोऽसिन भस्वानार्द्रदानुः शम्भुर्मयो भूरभिमावाहि स्वाहा मारुतोऽसि मरुताङ्गणः शम्भुर्मयो भुवरभिमावाहि स्वाहा वसुरसि दुवस्वान् शम्भुर्मयो भूरभिमावाहि स्वाहा पर्वतमन्त्रः प्रपर्वतस्य वृषभस्य पृष्ठान्नावश्चरन्ति स्वसि च इयानाः ता आववृत्रन्नधरा गुदक्ता अहिं बुध्यमनुरीयमाणः विष्णोर्विक्रमणमसि विष्णोर्विक्रान्तमसि विष्णोः क्रान्तमसि संवत्सरमन्त्रः संवत्सरोऽसि परिवत्सरोऽसि दावत्सरोऽसि द्वत्सरोऽवित्सरोऽसि उखस्ते कल्पन्ताम् अहोरात्रास्ते कल्पन्ताम् अर्धमासास्ते कल्पन्ताम् मासास्ते कल्पन्ताम् ऋतवस्ते कल्पन्तागुंसवसरस्ते कल्पताम् मा प्रेत्या एत्यै सञ्च च प्रचसारय
सुपर्णचिदसितया देवतयाङ्गिरिरस्वध्रुवः सीद ऋतुमन्त्राः तत्रादौ वसन्तर्तुमन्त्रः वसन्तेन ऋतुना देवा वसवस्त्रिवृतास्तुताः रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मर्तुमन्त्रः ग्रीष्मेण ऋतुना देवा रुद्राः पञ्चदशे स्तुताः बृहताजससा बलगुं हविरिन्द्रे वयो दधुः वर्षा ऋतुमन्त्रः वर्षाभिऋतुना द्वितीया सोमे सप्तदशे स्तुताः वैरूपेण विसौजसा हविरिन्द्रे वयो दधुः। तो प्रिय दर्शकों, ये 300 मंत्र यहाँ तक हो गए हैं, आप इन्हें तैयार करें। अगले मंत्र आपको अगले वीडियो में प्राप्त होंगे। चैनल को अवश्य सब्सक्राइब करें, लाइक करें, शेयर करें। हर हर महादेव।